वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः प्रथमतः स्वागतं व्याहरामि। अहं एसएलपी आञ्जनेय शर्मा। अद्य निर्दिश्यमानस्य आदेशा भवन्ति इति परिभाषाम् अध्यापयामि। एषा परिभाषा सुदीर्घं व्याख्याता वर्तते परिभाषेन्दुशेखरे। अतः एकस्मिन् पाठे न समापयितुं शक्यते इति धिया अत्र विभागः कृतः। एकस्मिन् विभागे केचन विषयाः, अपरस्मिन् विभागे अवशिष्टांशाः इत्येवं पाठद्वयेन एषा परिभाषा अध्याप्यते। तत्र प्रथमभागे विद्यमानाः मुख्याः अंशाः, पाठ्यांशस्य मुख्याः अंशाः, परिभाषायाः अवतरणिकाग्रन्थविचारः, सामान्यतः परिभाषार्थः कः, यतोहि विशिष्य परिभाषार्थः अनन्तरं वक्ष्यते, एतत् परिभाषाश्रयणेन इष्टसिद्धिः अनिष्टवारणञ्च कथं जातं, परिभाषासिद्धिप्रकारः कः, पाणिनिरीत्या षष्ठीस्थाने योगा इति सूत्रम् आवर्तते, तत्र प्रथमस्य प्रसिद्ध एव अर्थः आवृत्तद्वितीयसूत्रस्य अर्थानुसारेण निर्दिश्यमानपरिभाषा सिद्धा। एतदनुसारेण निर्दिश्यमानपरिभाषायाः विशिष्टः कश्चन अर्थः लभ्यते इत्यादयः अंशाः अस्मिन् पाठे मुख्याः भवन्ति। अत्र आदौ उपोद्घातः। एतावत्पर्यन्तम् इतः प्राक्पाठे अस्माभिः ज्ञातम् आगमसमभिव्याहारे आगमविशिष्ट एव आगमी अर्थबोधकः, न तु आगमरहितः आगमी। आगमरहितः आगमी तु निरर्थकः इति ज्ञातः। आगमविशिष्टे आगमप्राग्वर्ति धर्मातिदेशः क्रियते यदागमपरिभाषया इति च ज्ञातं। ततश्च प्राणिदापयति प्राणिदापयति इत्यादौ पुगागम विशिष्ट एव दा शब्दः दाधाघवदाप इति सूत्रे दा शब्देन गृह्यते, तस्यैव घुसंज्ञा भवति। तस्यैव नेर्गद नद पत पद घु मास्यति हन्ति याति वाति द्राति प्साति वपति वहति शाम्यति चिनोति देग्धिषु च इति सूत्रे घुपदेन ग्रहणं भवति। इत्युक्ते दाप् इति पुगागम विशिष्टस्यैव दाशब्दत्वात् घुशब्देन ग्रहणं भवति। तस्मात् प्रणिदापयति इत्यत्र नेः नस्य नत्वं भवति निर्गद इत्यादि सूत्रेण। इत्यादिकं सर्वं पूर्वस्मिन् पाठे ज्ञातम् यदागमपरिभाषा अध्ययनद्वारा। इदानीं ज्ञास्यामः क्वचित् आगमविशिष्टस्य आगमिबोधकशब्देन ग्रहणं न भवति इति। अर्थात् यदागमपरिभाषा क्वचित् न प्रवर्तते इति। इदानीं परिभाषायाः अवतरणिकाग्रन्थविचारः। यदागमपरिभाषायाः स्वीकारे उदस्थात् इत्यादि रूपाणि न सिद्ध्यन्ति इति शङ्का वर्तते। कथम् इति अत्र प्रक्रियाद्वारा ज्ञास्यामः। उद् इत्युपसर्गपूर्वकात् स्था धातोः लुङ् लकारे तिपि धातोः अडागमे इतश्च इति सूत्रेण तिप्रत्यये इकारस्य लोपे धातोः च्लिप्रत्यये सिजादेशे गातिस्था घुपा भूभ्यः सिचः परस्मैपदेषु सूत्रेण सिचो लुकि उद्
अस्थात् इति रूपं भवति। परन्तु उद् अस्थात् इति दशायाम् अडागम विशिष्टे स्था धातौ पूर्वोक्त परिभाषया यदागम परिभाषया स्था धातुत्वातिदेशात् उद् स्थानम् उत्थानम् इत्यत्रैव उद् अस्थात् इत्यत्रापि उदः स्थास्तंभोः पूर्वस्य इति सूत्रेण पूर्वसवर्णादेशः प्राप्नोति अस्थात् इत्यस्यापि। यदि पूर्वसवर्णादेशः अंगीक्रियेत तदा आदेः परस्य इति परिभाषया उदः परस्य अस्था इत्यस्य आदिवर्णस्य अकारस्य भवन् पूर्वसवर्णादेशः संवार नाद घोष अल्पप्राणरूप बाह्य प्रयत्न साम्यात् दकारादेशः स्यात्। तथा च उद् स्थात् इत्येवम् अनिष्टं रूपं स्यात् न तु उदस्थात् इति इष्टं रूपम्। कथम् एतदनिष्टवारणं कथं वा इष्टसाधनम् इति शंका। अस्याः शंकायाः समाधानपरतया अवतारिता एषा परिभाषा निर्दिश्यमानस्य आदेशा भवन्ति इति। इदानीं सामान्यतः परिभाषायाः अर्थं पश्यामः, अनन्तरं विशिष्य परिभाषार्थं ज्ञास्यामः। परिभाषायां निर्दिश्यमानस्य इति पदस्य उच्चार्यमाणस्य इत्यर्थः। आदेश विधायक शास्त्रे षष्ठी प्रकृतितया इति पदम् अध्याहार्यम्। एतत् परिभाषा मूलभूत भाष्यादि परिशीलनेन अयम् अध्याहारः कर्तव्यः इति ज्ञायते। तथा च आदेश विधायक शास्त्रे साक्षात् षष्ठी प्रकृतितया उच्चार्यमाणस्य शब्दस्य स्थाने एव आदेशाः भवन्ति न तु शास्त्रांतर सहकारेण प्रतीयमानस्य स्थाने इति परिभाषायाः अर्थः। प्रकृते उदः स्थास्तंभोः पूर्वस्य इत्यत्र साक्षात् षष्ठी प्रकृतितया निर्दिश्यमानः स्था शब्द एव। इत्युक्ते अत्र षष्ठी कुत्र वर्तते? स्थास्तंभोः इत्यत्र षष्ठी वर्तते। षष्ठी प्रकृतितया निर्दिश्यमानः स्था इति स्तंभ इति। अतः उद् स्थानम् उत्थानम् इत्यत्र उदः परस्य स्था शब्दस्यैव पूर्वसवर्णादेशः भवति। तस्यैव सूत्रे षष्ठी प्रकृतितया निर्दिष्टत्वात् न तु उद् अस्थात् इत्यादौ। अस्था इत्यस्य कुतः अस्था इत्यस्य स्था धातुत्वं तादृशस्य उदः स्थास्तंभोः पूर्वस्य इति सूत्रे षष्ठी प्रकृतितया निर्दिश्यमानत्वञ्च यदागम परिभाषा सहकारेणैव प्रतीयते न तु तत्सहकारं विना साक्षात्। अतः अस्था इत्यस्य साक्षात् षष्ठी प्रकृतितया निर्दिश्यमानत्वाभावात् न पूर्वसवर्णादेशः। इदानीं निर्दिश्यमानस्य आदेशा भवन्ति इति परिभाषा कथं सिद्ध्यति, तस्याः सिद्धिप्रकारः कथम् इति पश्यामः। निर्दिश्यमानस्य आदेशा भवन्ति इति परिभाषा षष्ठी स्थाने योगा इति सूत्रार्थभूता, न तु ज्ञापकसिद्धा नापि लोकन्यायसिद्धा। तथा हि षष्ठी स्थाने योगा इति सूत्रम् अनिर्धारित संबंध विशेषा षष्ठी स्थाने योगा बोध्या इत्यर्थं बोधयति इति सिद्धांत कौमुद्यादि पठनेन अस्माभिः ज्ञातं। परन्तु तदर्थबोधनाय एतत् सूत्रं नावश्यकं, तस्य अर्थस्य व्याख्यानादेव सिद्धेः
इत्युक्त्वा तत्र भाष्ये एवम् उक्तं न तर्हि इदानीम् अयं योगः वक्तव्यः न तर्हि इदानीम् अयं योगः वक्तव्यः वक्तव्यश्च किं प्रयोजनं षष्ठ्यन्तं स्थानेन यथा युज्यते यतः षष्ठी उच्चरिता किं कृतं भवति निर्दिश्यमानस्य आदेशा भवन्ति इति परिभाषा न कर्तव्या भवति इति तत्र उक्तं तस्य कः आशयः इत्युक्ते षष्ठीस्थाने योगा इति सूत्रं किमर्थमागतम् इत्युक्ते युकोयणचि इत्यादौ इकः इत्यादि पदेषु या षष्ठी श्रूयते सा षष्ठी निवर्च्य निवर्तक भाव संबंधार्थिका न तु अन्य संबंधार्थिका इति बोधनाय इदं सूत्रं पाणिनिना कृतम् इति परन्तु शब्दस्य शब्दान्तरेण सह कोऽन्योऽपि सम्बन्धः अन्यदतः स्थानात् इत्यादि उक्त्वा अपि च तत्र इकः इत्यादौ स्थाने निवर्च्य निवर्तक भाव संबंधेव इयं षष्ठी इति व्याख्यास्यामि इति एतादृश कथनेन भाष्यकारः प्रसिद्धार्थबोधनाय इदं सूत्रं नापेक्षितम् इति प्रत्याख्यातवान् अनन्तरं तर्हि इदं सूत्रं नापेक्षितम् इति शङ्कायां वक्तव्यमेव तेन निर्दिश्यमानस्य आदेशा भवन्ति इति परिभाषा सिद्ध्यति इति बोधितम् तथा च भाष्यकाररीत्या षष्ठीस्थाने योगा इति एकमेव सूत्रं तस्य आवृत्त्यादिकं किमपि नास्ति परन्तु उत्तरत्र परिभाषेन्दुशेखरकाररीत्या सूत्रे आवृत्त्या अर्थवर्णनं क्रियते अतः तथा मया उच्यते अत्र भाष्यदृष्ट्या आवृत्त्यादिकं किमपि नास्ति इति ततश्च एकस्य षष्ठीस्थाने योगा इति सूत्रस्य अर्थः भाष्यदृष्ट्या निर्दिश्यमानस्य आदेशा भवन्ति इति परिभाषार्थ एव तत्र षष्ठीस्थानयोगसूत्रस्यापि अर्थः इति भाष्यात् ज्ञायते तथापि सूत्रकारदृष्ट्या वा मंद मध्यमाधिकारिणः मनसि निधाय वा परिभाषेन्दुशेखरे अन्यथा व्याख्यातं षष्ठीस्थाने योगा इति सूत्रं तथा हि षष्ठीस्थाने योगा इति सूत्रम् आवर्तते तत्र आद्यस्य अनिर्धारित संबंध विशेषा षष्ठी स्थाने योगा बोध्या इत्युक्ते निवर्त निवर्तक भाव निवर्त्य निवर्तक भाव रूप संबंधार्थिका षष्ठी इति प्रसिद्ध एव अर्थः इदम् आद्यं सूत्रम् इकोयणचि इत्यादौ इकः इत्यत्र षष्ठी निवर्च्य निवर्तक भाव रूप संबंधार्थिका इति बोधयति तथा च सुधी उपास्य इत्यादि लक्ष्येषु इक् निवर्त्यः यण् तु निवर्तकः इति ज्ञातुं शक्यते आवृत्त द्वितीय सूत्रस्य षष्ठीस्थाने योगा इति सूत्रस्य अर्थसिद्धि प्रकारः अर्थश्च एवं भवति तत्र षष्ठीस्थाने योगा इत्यत्र षष्ठी इति पदस्थले यतः तत् प्रकृतिभूतं शब्दस्वरूपम् इति अध्याहार्यं तत् किमर्थम् इति चेत् समाधानमिदं षष्ठीस्थाने योगा इति सूत्रं प्रथमतः प्रत्याख्याय अनन्तरं भाष्ये उक्तं खलु न तर्हि इदानीम् अयं योगः वक्तव्यः वक्तव्यश्च किं प्रयोजनं षष्ठ्यन्तं स्थानेन यथा युज्येत यतः षष्ठी उच्चारिता किं कृतं भवति निर्दिश्यमानस्य आदेशा भवन्ति इति परिभाषा न कर्तव्या भवति इति प्रकृत सूत्र भाष्ये यतः षष्ठी उच्चारिता इति वचनात् ज्ञायते अत्र यतः तत् प्रकृतिभूतं शब्दस्वरूपम् इति पदानि अध्याहार्याणि इति
एवं निर्दिश्यमानम् इति पदमपि अध्याहार्यं। निर्दिश्यमानम् इत्यस्य उच्चार्यमाणम् इत्यर्थः। एतादृश अर्थबोधकस्य निर्दिश्यमानपदस्य आवृत्तिः कर्तव्या। तत्र एकः निर्दिश्यमानशब्दः लक्षणया निर्दिश्यमानसजातीयम् इति अर्थं बोधयति। द्वितीयः निर्दिश्यमानशब्दः लक्षणया निर्दिश्यमानसजातीय अवयवरूपः इति अर्थं बोधयति। स्थाने योगा इत्यत्र योगशब्दः कर्मणि घयन्तः युज्यते इति तस्य अर्थः। तथा च आवृत्तद्वितीयसूत्रस्य अर्थः एवं फलति। पाणिनिना आदेशविधायकसूत्रे यतः शब्दस्वरूपात् षष्ठी उच्चरिता तत् षष्ठीप्रकृतित्वेन निर्दिष्टं यत् शब्दस्वरूपं तादृश निर्दिश्यमान षष्ठी प्रकृति सजातीयं तादृश निर्दिश्यमान षष्ठी प्रकृत्यवयवरूपं वा स्थानेन युज्यते। निवर्च्य निवर्तक भाव संबंधेन अथवा स्थाने इति शब्देन युज्यते इति तस्य अर्थः फलति। तेन किं निवार्यते इत्युक्ते यदागम परिभाषा लब्धम् आगम विशिष्टं येन विधिस्तदन्तस्य इति सूत्र प्राप्तं तदन्तं वा यत् प्रतीयमानं सूत्रे साक्षात् अनिर्दिष्टं तत् स्थानेन न युज्यते। इत्युक्ते सूत्रे साक्षात् षष्ठी प्रकृतितया यत् निर्दिश्यते तदेव स्थानेन युज्यते। यत् सूत्रांतर सहकारेण वा परिभाषांतर सहकारेण वा प्रतीयते षष्ठी प्रकृतितया तत्तु स्थानेन न युज्यते इति अपि आवृत्त द्वितीय सूत्रस्य अर्थः फलति। एवं अर्थं बोधयतः आवृत्तस्य षष्ठी स्थाने योगा इति द्वितीय सूत्रस्य अर्थभूता एव एषा निर्दिश्यमान परिभाषा इति सिद्धम्। एतदनुसारेण निर्दिश्यमान परिभाषायाः अपि कश्चन विशिष्टः अर्थः अस्माभिः ऊहनीयः। उक्तं खलु निर्दिश्यमान परिभाषा षष्ठी स्थाने योगा इति सूत्रार्थभूता इति। तस्य सूत्रस्य अर्थः इदानीं वर्णितः। तदनुसारेण निर्दिश्यमान परिभाषायाः अपि अर्थः अस्माभिः वर्णनीयः। निर्दिश्यमानस्य आदेशा भवन्ति इति परिभाषायामपि निर्दिश्यमानपदम् आवर्त्य एकस्य निर्दिश्यमान सजातीय शब्दस्वरूपम् इति अन्यस्य निर्दिश्यमान सजातीय शब्दस्वरूप अवयवरूपम् इति च अर्थः लक्षणया वर्णनीयः। तथा च एतत् परिभाषा मूलभूत षष्ठी स्थाने योगा इति सूत्रभाष्यस्य सहकारेण परिभाषार्थः एवं फलति। आदेश विधायक शास्त्रे पाणिनिना षष्ठी प्रकृतितया यः शब्दः निर्दिश्यमानः अथवा निर्दिष्टः तत् सजातीय शब्दस्य तथा निर्दिश्यमान शब्द सजातीय शब्द अवयवस्य च स्थाने आदेशाः भवन्ति न तु शास्त्रांतर सहकारेण प्रतीयमानस्य षष्ठी प्रकृति भूतस्य इति परिभाषार्थः फलति। अयमेव पूर्वमुक्तः विशिष्टार्थः इति। षष्ठी प्रकृतितया निर्दिश्यमान एव स्थानेन युज्यते इति व्याख्या कृता खलु। एषा व्याख्या कैयटादि विरुद्धा वा इति प्रतीयते। कैयटादि विरुद्धा वा इति शंका जायते, परन्तु तथा नास्ति। इदानीं तत् कीदृशी सा शंका इत्युक्ते षष्ठी स्थाने योगा इति सूत्रे उक्तं खलु भाष्यं न तर्हि इदानीं वयं योगः वक्तव्यः वक्तव्यश्च
किं प्रयोजनं षष्ठ्यन्तं स्थानेन यथा युज्येत यतः षष्ठी उच्चरिता किं कृतं भवति निर्दिश्यमानस्य आदेशा भवन्ति इति परिभाषा न कर्तव्या भवति इति षष्ठीस्थाने योगा इति सूत्रस्थ भाष्य व्याख्यावसरे कैयटेन उक्तम् अस्यैव सूत्रस्य निर्दिश्यमानस्य आदेशा भवन्ति इत्ययमर्थः। अत्र सूत्रे षष्ठीति षष्ठ्यन्तं गृह्यते षष्ठीस्थाने योगा इति सूत्रे षष्ठीति पदेन षष्ठ्यन्तं गृह्यते षष्ठ्यन्तमेव निर्दिश्यमानं स्थानेन युज्यते न तु प्रतीयमानम् इत्यर्थः इति कैयटेन व्याख्यातम्। अत्र परिभाषेन्दुशेखरेपि निर्दिश्यमान परिभाषा व्याख्यावसरे ग्रंथकृता उक्तं षष्ठीस्थाने योगा इति सूत्रम् आवर्तते तत्र द्वितीयस्य अयमर्थः षष्ठ्यन्तं निर्दिश्यमानम् अर्थात् उच्चार्यमाणम् उच्चार्यमाण सजातीयमेव निर्दिश्यमान अवयवरूपमेव वा स्थानेन स्थाननिरूपित संबंधेन युज्यते न तु प्रतीयमानम् इति तेन इदं परिभाषारूपं वचनं सिद्धम् इति परिभाषेन शेखरेपि उक्तम्। इदानीम् अत्रापि षष्ठ्यन्तम् इत्येव वर्तते कैयटेपि षष्ठ्यन्तम् इति उक्तं तन्मूलभूत भाष्येपि द्रष्टुं शक्यते षष्ठ्यन्तम् इति वर्तते तथा च मूलग्रन्थेषु षष्ठ्यन्तं स्थानेन युज्यते इति लिखिते भवता षष्ठी प्रकृतितया निर्दिश्यमान एव स्थानेन युज्यते इति व्याख्यानं कैयटादि व्याख्यान विरुद्धं भवति खलु इति शंका जायते। एतादृश शंकायाः समाधानम् एवमाभाति षष्ठ्यन्तम् इत्यत्र षष्ठी अन्ते अन्ते नाम परसमीपे यस्य तत् शब्दस्वरूपं षष्ठ्यन्तम् इति विवक्षितं तैः यैः षष्ठ्यन्तम् इति पदं लिखितम् अथवा व्याख्यातं तेषां मनसि षष्ठ्यन्तम् इत्यनेन षष्ठी अन्ते परसमीपे यस्य तत् शब्दस्वरूपं षष्ठ्यन्त शब्देन विवक्षितं यतः षष्ठी उच्चरिता इति सूत्र भाष्य परिशीलने एवमेव प्रतिभाति तथा च षष्ठ्यन्तम् इत्यस्य षष्ठी प्रकृतिभूतं षष्ठी प्रकृतितया यत् उच्चारितं तत् शब्दस्वरूपम् इत्येव अर्थः इति अर्थात् षष्ठी प्रकृतिरेव षष्ठ्यन्त शब्देन अत्र भाष्ये कैयटादिषु च उक्तः इति प्रतिभाति। एवं फलितस्य परिभाषार्थस्य लक्ष्ये समन्वयः उदः परस्य पूर्वसवर्णादेश विधायके उदः स्थास्तंभोः पूर्वस्य इति सूत्रे स्थास्तंभोः इत्यत्र षष्ठी वर्तते तत् प्रकृतितया निर्दिष्टं शब्दस्वरूपं स्था स्तंभ इति तस्यैव तत् सूत्रविहितः पूर्वसवर्णादेशः भवति तेन उद् स्थानम् उत्थानम् इत्यादिष्वेव सूत्रप्रवृत्तिः उद् अस्थात् उदस्थात् इत्यादौ तु अस्था इति षष्ठी प्रकृतितया साक्षात् न निर्दिष्टः किन्तु यदागम परिभाषा सहकारेणैव अस्था इति अडागम विशिष्टोपि षष्ठी प्रकृतित्वेन प्रतीयते तादृशस्थले उदस्थास्तंभोः पूर्वस्य इति सूत्रं न प्रवर्तते इति फलितः अर्थः। अत्र निर्दिश्यमान पदेन लक्षणया निर्दिश्यमान सजातीयम् इत्यर्थः किमर्थं स्वीकृतः इति शंका जायते। परिभाषायां तावत् निर्दिश्यमानस्य आदेशा भवन्ति इत्येव वर्तते। भवद्भिः व्याख्याने
निर्दिश्यमानपदम् आवर्त्य लक्षणया अर्थद्वयम् उक्तं। किमर्थम् एवम् उक्तम् इति शङ्का। तत्र प्रथम अर्थविषये शङ्का। इदानीं निर्दिश्यमानपदेन लक्षणया निर्दिश्यमानसजातीयम् इत्यर्थः किमर्थं स्वीकृतः इति चेत् अत्र इदं समाधानम्। सूत्रे निर्दिश्यमाना षष्ठी प्रकृतिः उदस्थास्तम्भोः पूर्वस्य इति सूत्रविषये चिन्तयामः। उदस्थास्तम्भोः पूर्वस्य इति सूत्रे निर्दिश्यमाना षष्ठी प्रकृतिः इत्युक्ते स्थास्तम्भो इति। सा प्रकृतिः कुत्र वर्तते? सूत्रे एव वर्तते, न तु उद्स्थानम् उत्थानम् इत्यादि प्रयोगेषु। सूत्रस्थस्थाधातौ पूर्वसवर्णादेशः नापेक्षितः केनापि सूत्रकृतापि, किन्तु उत्थानम् इत्यादि प्रयोगस्थस्य स्थाधातोरेव पूर्वसवर्णादेशः इष्टः। प्रयोगस्थस्य स्थाधातोः सूत्रे निर्दिश्यमानत्वाभावात् लक्षणया निर्दिश्यमानपदेन निर्दिश्यमानसजातीयः इत्याद्यर्थः गृहीतः। प्रयोगस्थस्तु स्थाधातुः सूत्रनिर्दिष्ट स्थाशब्द सजातीय एव भवति इति कृत्वा तत्र दोषो न भवति, सूत्रं यथेच्छं प्रवर्तते। न च सूत्रनिर्दिष्टे षष्ठी प्रकृतितया निर्दिष्टे शब्दस्वरूपे सूत्रं न प्रवर्तते, किन्तु सूत्रे षष्ठी प्रकृतितया निर्दिष्ट शब्द सजातीये प्रयोगस्थे शब्दे एव आदेश विधायक शास्त्रं प्रवर्तते इति बोधनाय निर्दिश्यमानपदेन निर्दिश्यमान सजातीयम् इत्यर्थः लक्षणया स्वीकृतः। अनन्तरं शङ्का, निर्दिश्यमानपदेन निर्दिश्यमान सजातीयावयवः इति द्वितीयार्थः किमर्थं स्वीकृतः इति। तत्रापि इदं समाधानम्। अस्याः परिभाषायाः न केवलं स्थानषष्ठी स्थले प्रवृत्तिः, किन्तु अवयवषष्ठी निर्देशस्थलेपि प्रवृत्तिः अपेक्षिता। अतः निर्दिश्यमानपदम् आवर्त्य द्वितीयस्य षष्ठी प्रकृतितया निर्दिश्यमान शब्द सजातीय शब्दावयवस्य आदेशा भवन्ति इत्यप्यर्थः स्वीकृतः। अस्य उदाहरणं तु तदोस्सस्सावनञ्चयोः इत्यादि सूत्राणि, तदुदाहरणभूतानि अतिस्यः अतिसः इत्यादि लक्ष्याणि च। तदोस्सस्सावनन्त्ययोः इति सूत्रस्य अर्थं प्रथमतः पश्यामः। अत्र सूत्रे त्यदादीनामः इत्यतः त्यदादीनाम् इत्यनुवर्तते, अङ्गस्य इति च अधिक्रियते। निर्दिश्यमानपरिभाषया च निर्दिश्यमानसजातीयावयवस्य इत्यर्थकं निर्दिश्यमानस्य इति पदम् उपस्थाप्यते। तथा च त्यदाद्यन्तं यदङ्गं तत्र यः सूत्रे षष्ठी प्रकृतितया निर्दिश्यमान शब्दः तत्सजातीयो यः लक्ष्यस्थः शब्दः तदवयवयोः तकारदकारयोः सकारादेशो भवति इत्यर्थः फलति। अतिस्यः इत्यादौ समन्वयं च पश्यामः। ततः प्राक् अतिस्यः इति शब्दनिष्पत्तिं पश्यामः। अतिशयितः स्यः इति विग्रहे परादयो गताद्यर्थे प्रथमया इति वार्तिकेन अति त्यद् शब्दयोः समासे अतित्यद् इति जाते प्रथमा विभक्तौ एकवचने सुप्रत्यये त्यदादीनामः इति सूत्रेण त्यद् शब्दे दकारस्य अकारादेशे पररूपे च अतिथ्य सु इति जाते तदोस्सस्सावनञ्चयोः इति सूत्रेण त्यद् शब्दावयवस्य तकारस्य सकारादेशे अतिस्यः इति भवति। एवमेव अतिसः इत्यपि इति स्थितिः। अत्र तदोरिति सूत्रे षष्ठी प्रकृतितया निर्दिष्टः त्यदादिः त्यदादीनाम् इत्यनेन षष्ठी प्रकृतितया त्यदादिः निर्दिष्टः। तत् सजातीयः अतिस्यः इत्यादि प्रयोगस्थः तत् मूलभूत अतित्यद् इत्यादि प्रयोगस्थो वा त्यदादि शब्दः तदवयवः तकारः
तस्यैव सकारादेशः न तु साक्षात् षष्ठी प्रकृतितया निर्दिष्ट सजातीयस्यैव त्यदादेः सकारादेशः, किन्तु षष्ठी प्रकृतितया निर्दिष्ट शब्द सजातीया अवयवस्यैव सकारादेशो भवति। एवं मपर्यन्तस्य इत्यधिकारस्थं यूयवयौजसि इति सूत्रं तस्य उदाहरणम् अतियूयम् इत्यादि च अस्य उदाहरणं भवति। एतादृश द्वितीयार्थस्य तथा हि युष्मदस्मच्छब्दान्तं यदङ्गं तत्र यः सूत्रे षष्ठी प्रकृतितया निर्दिश्यमानः युष्मच्छब्दः अस्मच्छब्दश्च तत्सजातीयो यः लक्ष्यस्थः युष्मच्छब्दः अस्मच्छब्दश्च तदवयवः यः मपर्यन्तो भागः युष्मु अस्मु इति तस्य यूयवयौ स्तः जसि परे इत्यर्थः यूयवयौ जसि इति सूत्रस्य। इदानीम् अतियूयम् इति इत्यस्य प्रक्रियां पश्यामः। अतिक्रान्ताः त्वाम् इति विग्रहे अति युष्मच्छब्दयोः समासे तस्मात् जस् प्रत्यये अतियुष्मद् अस् इति स्थिते यूयवयौजसि इति सूत्रेण अतियुष्मच्छब्दे यः युष्मच्छब्दः सूत्रे निर्दिष्ट षष्ठी प्रकृतितया निर्दिष्टः तत्सजातीयः अतियूयम् इत्यादि इत्युक्ते अतियुष्मद् इत्यादि प्रयोगस्थः अस्मच्छब्दः तदवयव मपर्यन्तस्य युष्म इत्यस्यैव यूय आदेशो भवति। अत्र पुनः एकवारं वदामि। अतिक्रान्ताः त्वाम् इति विग्रहे अति युष्मच्छब्दयोः समासे तस्मात् जस् प्रत्यये अति युष्मद् अस् इति स्थिते यूयवयौजसि इति सूत्रेण अतियुष्मच्छब्दे यः युष्मच्छब्दः सूत्रे निर्दिष्टः तत्सजातीयः अतियूयम् इत्यादि तत्प्रकृतिभूत अतियुष्मत् इत्यादि प्रयोगस्थः युष्मच्छब्दः तदवयवमपर्यन्तस्य युष्मु इत्यस्यैव यूय आदेशो भवति। एवं अतिवयम् इत्यादावपि न तु षष्ठी प्रकृतितया निर्दिष्ट सजातीयस्य युष्मद् शब्दस्य अस्मच्छब्दस्य च यूयवयौ न भवतः। परिभाषायां निर्दिश्यमानपदेन लक्षणया निर्दिश्यमानसजातीयावयवः इति द्वितीयार्थस्वीकारस्य इदं फलम्। इत्युक्ते अवयवषष्ठी स्थलेपि अस्याः परिभाषायाः प्रवृत्ति सिद्धये एवं अर्थः स्वीकृतः। केचन व्याख्यातारः निर्दिश्यमानपदस्य आदेशविधायकशास्त्रीय षष्ठी प्रकृतिजन्य प्राथमिकोपस्थितिविषयः आदेशविधायकशास्त्रीय षष्ठी प्रकृतिजन्य प्राथमिकोपस्थितिविषयः इत्यर्थं वदन्ति। एतदनुसारेणापि लक्ष्ये समन्वयः कर्तुं शक्यते। तथा हि उदःस्थास्तम्भोः इति सूत्रे स्थास्तम्भोः इत्यत्र या षष्ठी तस्याः प्रकृतिः स्था स्तम्भ इति तज्जन्य प्राथमिकोपस्थितिविषयः स्था स्तम्भ इति भवति। स्थास्तम्भोः इति पदश्रवणोत्तरक्षणे तयोरेव उपस्थितत्वात् तस्यैव आदेशः संपद्यते न तु अडागमविशिष्टस्य अस्था उदस्थात् इत्यत्र विद्यमानस्य अस्था इत्यस्य यदा कुतः यदागमपरिभाषा बोधितः सः ततश्च अयं षष्ठी प्रकृत्या प्रथमम् उपस्थितो न भवति। षष्ठी प्रकृत्या
उद स्थास्तंभोः इत्यत्र षष्ठी प्रकृत्या प्रथमम् उपस्थितः स्थाधातुरेव यदागम परिभाषा सहकारेण द्वितीयवारम् अनन्तरम् उपस्थितः अस्था इति। अतः तस्य स्थाने उदस्थास्तंभोः पूर्वस्यादि सूत्रेण पूर्वसवर्णादेशो न भवति इति। परन्तु इदानीम् एवं परिष्कारस्वीकारेपि पूर्वोक्तः लाक्षणिकार्थः निर्दिश्यमान सजातीयः सजातीयावयवः इत्यर्थस्तु अत्रापि वर्तते एव, परन्तु निर्दिश्यमानपदस्य अर्थः कैश्चित् एवं व्याख्यातः इत्युक्त्वा अयमत्र प्रदर्श्यते, परन्तु तत्सजातीयः तत्सजातीयावयवः इत्यर्थस्तु अत्रापि न विस्मर्तव्यः। एतत् परिभाषाश्रयणेनैव जरायाजरसंज्ञतरस्याम् इति सूत्रस्य जराशब्दमात्रे प्रवृत्तिः न तु जराशब्दान्ते परमजराशब्दे इति इष्टसिद्धिः अनिष्टवारणञ्च भवति। तथा हि जरायाजरसंज्ञतरस्याम् इति सूत्रस्य अयमर्थः जराशब्दान्तस्याङ्गस्य जरस् आदेशः वा स्यात् अजादौ विभक्तौ परतः इति। अत्र जरा औ इत्यत्र जराशब्दः व्यपदेशवद्भावेन जराशब्दान्तः भवति इति कृत्वा तस्य जरस् आदेशः भवति, जरसौ इति रूपञ्च सिद्ध्यति। परमाचासौ जरा च परमजरा इति कर्मधारयात् औ प्रत्यये परमजरा औ इत्यत्र जरायाजरसंज्ञतरस्याम् इत्यनेन परमशब्दरहितस्य जराशब्दस्यैव जरसादेशः भवति, न तु परमशब्दविशिष्टस्य जराशब्दस्य। तत्र जरायाजरसंज्ञतरस्याम् इति सूत्रे षष्ठी जरायाः इत्यत्र वर्तते, इत्युक्ते जराशब्दोत्तरं वर्तते, तस्याः प्रकृतिः जरा इति तज्जन्यप्राथमिकोपस्थितिविषयः सूत्रस्थजराशब्दः तत्सजातीयः प्रयोगस्थः जराशब्दः इति तस्यैव आदेशप्रवृत्तिः। परमजरा निर्जरा इत्यस्य उपस्थितिस्तु येन विधिस्तदन्तस्य इति सूत्रसहकारेण पदाङ्गाधिकारे तस्य च तदन्तस्य च इति परिभाषासहकारेण वा जायते। अतः परमजरा इति न प्राथमिकोपस्थितिविषयः किन्तु द्वितीयोपस्थितिविषय एव। अतः तस्य सर्वस्यापि जरसादेशः न भवति। निर्दिश्यमानपरिभाषायाः लिङ्गं तत्र परिभाषाशास्त्राणि अथवा परिभाषाः विध्युपकारकाणि भवन्ति। का परिभाषा कस्मिन् विधिशास्त्रे प्रवर्तते, केन विधिशास्त्रेण सह एकवाक्यतां प्राप्य अर्थं बोधयति अथवा कस्य विधिशास्त्रस्य सहकारं करोति इत्यत्र किमपि लिङ्गम् अपेक्षितं। पाणिनिना तादृशलिङ्गं विधिशास्त्रे निक्षिप्यते। तादृशलिङ्गं दृष्ट्वा एषा परिभाषा तत्र गच्छति, तेन सूत्रेण सह एकवाक्यताम् आपद्यते, अनन्तरं तस्य सूत्रस्य अपेक्षितं सहकारं करोति इति स्थितिः। इदानीं निर्दिश्यमानपरिभाषायाः किं लिङ्गम् इति चेत् आदेशविधायकशास्त्रीय षष्ठ्यन्तपदश्रवणं निर्दिश्यमानपरिभाषायाः लिङ्गम्। आदेशविधायकशास्त्रे यदि षष्ठ्यन्तं पदं श्रूयते तदा निर्दिश्यमानपरिभाषा तत्र गच्छति, तेन सूत्रेण सह एकवाक्यतां प्राप्य तत्सूत्रस्य अपेक्षितं सहकारं करोति। इदानीं पादः पत् तदोस्सस्सावनन्त्ययोः जरायाजरसंज्ञतरस्याम् उदः स्थास्तंभोः पूर्वस्य इत्यादि सूत्रेषु आदेशविधायकेषु पादः त्यदादीनां जरायाः स्थास्तंभोः इति षष्ठ्यन्तपदश्रवणरूपं लिङ्गम् अस्ति। अतः निर्दिश्यमानपरिभाषा
निर्दिश्यमानस्य इति पदं तत्र उपस्थापयति। तेन तत्र अवयवषष्ठी वा स्थानषष्ठी वा इति दृष्ट्वा तदनुसारेण निर्दिश्यमानस्य इति पदस्य निर्दिश्यमान सजातीयस्य इति वा निर्दिश्यमान सजातीय शब्द अवयवस्य इति वा अर्थः तत्र निर्णयो भवति। यथा पूर्वम् अस्माभिः दृष्टं तदोस्सस्सावनञ्चयोः यूयवयौजसि इत्यादौ तथैव वर्तते। अवयवषष्ठी स्थले निर्दिश्यमान सजातीय अवयवस्य इत्यर्थः स्वीकृतः, अन्यत्र तु निर्दिश्यमान सजातीयस्य इत्यर्थः स्वीकृतः। इदानीम् एतत् परिभाषा स्वीकारे अस्य चिवौ इत्यादौ कश्चन दोषः प्रसज्यते, तत् परिहारः कथम् इति इदानीं द्रष्टव्यम्। आदेशविधायकशास्त्रीय षष्ठ्यन्तपदश्रवणम् एतत् परिभाषा प्रवृत्तिलिङ्गम्। अनन्तरं शास्त्रान्तरसहकारेण या षष्ठी प्रकृतित्वेन प्रतीयते तस्य स्थाने आदेशाः न भवन्ति इत्यादि अर्थः। एतादृशलिङ्गं यदा सर्वम् अस्माभिः गृहीतम् अनन्तरं शङ्का भवति अस्य च्वौ इति सूत्रे। अस्य च्वौ इति सूत्रं किं करोति? अकारस्य स्थाने ईकारादेशो भवति च्विप्रत्यये परे। तत्र अस्य इति स्थानषष्ठी दृष्ट्वा निर्दिश्यमानस्य इति पदम् उपस्थापयति निर्दिश्यमानपरिभाषा। तथा च ईकारादेशविधायकसूत्रे षष्ठी प्रकृतितया निर्दिश्यमानस्य अकारस्य ईकारादेशो भवति च्वौ परे इत्यर्थः सम्पद्यते। तेन शुक्ली भवति इत्यत्र अस्य ईकारः सिद्ध्यति। शुक्लशब्दे अकारस्य ईकारः भवति। तत्र अशुक्लः शुक्लः सम्पद्यते इत्यर्थे शुक्लशब्दात् च्विप्रत्यये चकारः इकारः संज्ञालोपाभ्यां गच्छतः वकारूपी वेरभुक्तस्य इत्यनेन गच्छति। इदं सर्वं ज्ञातमेव अस्माभिः पूर्वम्। इदानीं भूधातुः अनुप्रयुज्यते। तथा च शुक्ल भवति इति स्थिते अस्य च्वौ इति सूत्रेण शुक्लशब्दे अन्त्यस्य अकारस्य इत्युक्ते ह्रस्वाकारस्य ईकारे शुक्ली भवति इति सिद्ध्यति। तत् इष्टमेव। परन्तु अमाला माला संपद्यते माली भवति इत्यत्र तु माला शब्दे अन्त्यस्य आकारस्य इष्टः ईकारः न प्राप्नोति। यतः अस्य इति षष्ठ्यन्तपदेन ह्रस्वस्यैव षष्ठी प्रकृतितया उपस्थितिरस्ति साक्षात्। दीर्घस्य तु इत्युक्ते माला इत्यादौ आकाररूप दीर्घस्य तु अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रसहकारेणैव उपस्थितिः। अस्य च्वौ इत्यत्र अपदेन केवलं ह्रस्वस्य उपस्थितिः भवति। यदि दीर्घोऽप्यपेक्षितः अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रसहकारेणैव दीर्घाकारः ग्रहीतुं शक्यते। परन्तु इदानीं दीर्घाकारः शास्त्रान्तरसहकारेणैव षष्ठी प्रकृतितया प्रतीयते, न तु साक्षात् सूत्रे षष्ठी प्रकृतितया निर्दिष्टः। अतः माली भवति इत्यादौ आकारस्य ईकारः न भवति। तत् कथम् इति शङ्का जायते। अत्र इदं समाधानम्। ऐवुन् इत्यादि सूत्रेषु अक्षरसमाम्नाये आ इ इत्यादिभिः अत्व इत्व प्रभृति जातय एव निर्दिष्टाः, न तु आ इ इत्यादि व्यक्तयः। इति पक्षे अत्वजातिः ह्रस्व दीर्घ प्लुतेषु सर्वत्र भवति। अतः ऐवुन् इत्यत्र अपदेन अत्वजात्याक्रान्ताः आ इत्यादयः अष्टादश भेदाः बोध्यन्ते।
तथा च अस्य च्वौ इत्यादौ अपदेनापि अष्टादश भेदाः स्वयमेव बोध्यन्ते, शास्त्रान्तरसहकारः नापेक्षितः। अतः सूत्रे अस्य इत्यत्र षष्ठीप्रकृतितया दीर्घाकारोऽपि उपस्थित एव इति कृत्वा माली भवति इत्यादौ आकारस्य ईकारः सुलभ एव इति अत्रेदं बोध्यम्। अक्षरसमाम्नाये अकारादिव्यक्तय एव निर्दिष्टाः इति एकं मतम्, अत्व इत्वादि जातय एव निर्दिष्टाः इति अपरं मतम्। तत्र व्यक्तिपक्षे अक्षरसमाम्नायस्थ व्यक्तेः सदृशव्यक्तयः याः सन्ति तासां तज्जातीयानां दीर्घादीनाम् अष्टादश भेदानां च बोधनाय अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रम् अपेक्षितम्। इत्युक्ते अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रसहकारेणैव दीर्घादीनाम् उपस्थितिर्भवति। जातिपक्षे तु अत्वजातिरेव निर्दिष्टा इति जातौ कार्य असंभवात् तदाश्रयव्यक्तौ एव शास्त्रबोधितकार्यं प्रवर्तनीयं। तदाश्रयव्यक्तिः का व्यक्तिः स्वीकार्या इत्यत्र विनिगमकाभावात् तज्जात्याश्रयेषु सर्वास्वपि व्यक्तिषु शास्त्रबोधितकार्यं प्रवर्तनीयं। तथा च तज्जात्याश्रयाणां सर्वासां व्यक्तीनाम् अणुदित्सूत्रसहकारं विनैव उपस्थितिर्भवतीति अणुदित्सूत्रे अण्ग्रहणं प्रत्याख्यातं भाष्ये इति अस्माभिः मनसि स्थापनीयं। तथा च सिद्धान्तभूत जातिपक्षाश्रयणे अस्य च्वौ इत्यत्र अस्य इति षष्ठी प्रकृतितया दीर्घाकारस्यापि उपस्थितिः सूत्रान्तरसहकारं विनैव अस्ति इति माली भवति इत्यादौ ईकारादेशप्रवृत्तौ न कोऽपि बाधः। एतावत्पर्यन्तं निर्दिश्यमानस्य आदेशा भवन्ति इति परिभाषा विषये केचन विषयाः अस्माभिः ज्ञाताः। अवशिष्टान् अंशान् अनन्तरपाठे ज्ञास्यामः। एतावता उपसंहरामि।